नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रे वित्तालयसेवनानि विपुलीकर्तुं तथा विदेशनिक्षेपानि आकर्षयितुं च नूतनवित्तालय अनुमतिं प्रदातुं रिसर्व् बैंक केन्द्रवित्तालय संघः पद्धतिम् आविष्करोति। नॉन बैंकिंग फैनान्स् NBF संघानपि सम्पूर्णवाणिज्यवित्तालयरूपेषु परिवर्तयितुं च पद्धतिरस्ति। यदि सम्भवेत् तर्हि विदेशमूलधननिक्षेपं सम्पूर्णतया आकर्षयितुम् अनेन शक्यते इति विश्वासः। केरळराज्ये मुत्तूट् फिन्कॉर्प्, मुत्तूट् फिनान्स्, मणप्पुरम फिनान्स् संघानां च नूतनवित्तालय अनुमतिम् आदातुं शक्यन्ते। तादृशरीत्या रिलयन्स् इण्डस्ट्रीस्, अदानी संघः प्रभृति भारतीय अग्र कॉर्पोरेटेड् स्थापनानि च वित्तालय मेखलासु आगन्तुं शक्यन्ते। 10 वर्षात् परम् इदं प्रथमतया एव केन्द्रवित्तालय संघः नूतनवित्तालय अनुमतिं प्रदाति। वन्दे भारत रेल यात्रिकानां कृते सर्वेषु निस्थानेषु तत्कालीन आरक्षणसौकर्याणि कृत्वा दक्षिण रेल्वे संघः। एतद्द्वारा रेल यानानि निस्थानागमनस्य पूर्वमेव यात्राचिटिकानि पञ्जीकर्तुं शक्यते। गुरुवारादारभ्य चेन्नई मेखलासु यात्रां कुर्वत्सु 8 वन्दे भारत यानेषु नूतनयात्रासुविधा प्राबल्ये अस्तीति रेल्वे संघः न्यवेदयत्। पूर्वं वन्दे भारत रेल यानेषु यात्रायाः प्रस्थानात् परम् ऑनलाइन द्वारा आरक्षणं कर्तुं न शक्यते। धन्यवादः।